ओम श्री गुरुभ्यो नमः। अथ अष्टाध्यायी सूत्रपाठे अष्टमोऽध्यायः। प्रथमपादः। ओम सर्वस्य द्वे तस्य परमाम्रेडितम् अनुदात्तञ्च नित्यवीप्सयोः परेर्वर्जने प्रसमुपोदः पादपूरणे उपर्यद्यधतः सामीप्ये वाक्यादेरामन्त्रितस्यासूया सम्मतिकोपकुत्सनभर्सनेषु एकं बहुव्रीहिवत् आबाधे च कर्मधारयवदुत्तरेषु प्रकारे गुणवचनस्य अकृच्छ्रे प्रियसुखयोरन्यतरस्य यथा स्वे यथा यथं द्वन्द्वं रहस्यमर्यादावचनव्युत्क्रमणयज्ञपात्रप्रयोगाभिव्यक्तिषु पदस्य पदाद् अनुदात्तं सर्वमपादादौ आमन्त्रितस्य च युष्मदस्मदोषष्ठी चतुर्थी द्वितीयास्थयोर्वाम्नावौ बहुवचनस्य वस्नसौ ते मया वेगवचनस्य त्वामौ द्वितीयायाः न च वाहाहैव युक्ते पश्यार्थैश्चानालोचने सपूर्वाया प्रथमाया विभाषा तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः तिङतिङः न लुट निपादैर्यद्यदिहन्तकुविन्येच्चेच्चण्कच्चिद्यत्र युक्तं नः प्रत्यारम्भे सत्यं प्रश्ने अंगात् प्रातिलोम्ये हि च छन्द्यस्यनेकमपि साकाङ्क्षं यावद्यथाभ्यां पूजायां नानन्तरम् उपसर्गव्यपेतञ्च तु पश्यता हे पूजायाम् अहो च शेषे विभाषा पुरा च परीप्सायां नन्विद्यनुज्ञैषणायां किं क्रिया प्रश्नेनुपसर्गम प्रतिषिद्धं लोपे विभाषा एहि मन्ये प्रहासे लृट जात्वपूर्वं किं वृत्तञ्च चिदुत्तरम् आहो उदाहो चानन्तरं शेषे विभाषा गत्यर्थलोटालृण्य चेत्कारकं सर्वान्यत् लोट् च विभाषितं सोपसर्गमनुत्तमं हन्त च आम एकान्तरमामन्त्रितमनन्तिके यद्धिदु परं छन्दसि चनचिदिव गोत्रादितद्धितां रेणिदेष्वगतेः चादिषु च वायोगे प्रथमा हे दीक्षियायाम् अहेति विनियोगे चाहलोप एवेत्यवधारणं चादिलोपे विभाषा वैवावेदि छन्दसि एकान्याभ्यां समर्थाभ्यां यद्वृत्ता नित्यं पूजनात् पूजितमनुदात्तं काष्ठादिभ्यः सगतिरपि दिङ कुत्सने च सुप्यगोत्रादौ गतिर्गतौ तिङिचोदात्तवति आमन्त्रितं पूर्वमविद्यमानवत्
नामन्त्रिते समानाधिकरणे सामान्यवचनं विभाषितं विशेषवचने बहुवचनं सर्वस्य बहुवचनस्य शेषे हेति चतुर्दशा इति अष्टमाध्याये प्रथमः पादः। ओम श्री गुरुभ्यो नमः। अष्टाध्यायी सूत्रपाठे अष्टमाध्याये द्वितीयः पादः। पूर्वत्र सिद्धं न लोभस्सु स्वरसंज्ञातु विधिषु कृते न मुने उदात्तस्वरितयोर्यणः स्वरितोऽनुदात्तस्य एकादेश उदात्तेनोदात्तः स्वरितो वानुदात्ते पदादौ न लोभप्रातिपदिकान्तस्य न हि सम्बुद्ध्योः मादुपधायाश्च मतोर्वोऽयवादिभ्यः जयः संज्ञायाम् आसन्दीवदष्टीवच्चक्रीवत्कक्षीवद्द्रुमण्वच्चर्मण्वति उदन्वादुदधौ च राजन्वान् सौराज्ये छन्दसीरः अनोनुट नाद्घस्य कृपोरोलः उपसर्गस्यायतौ ग्रोयङि अजिविभाषा परे च घाङ्कयोः संयोगान्तस्य लोपः रासस्य धिजा झलोझलि ह्रस्वादङ्गाद इट ईटि स्को संयोगाद्योरन्ते च चोः कुः होडः दादेर्धातोर्गः वाद्रुहमुहष्णुहष्णिहां न होधः आहस्थः व्रश्च भ्रश्च सृजमृज यजराजभ्राजश्च शांशः एकाजो बशोभश्चन्दस्यध्वोः दधस्तथोश्च जलां जशोन्ते जशस्तथोर्दोधः षढोः कस्सि रदाभ्यां निष्ठातो नः पूर्वस्य जदः संयोगादेरादो धातोर्यन्वतः ल्वादिभ्यः ओदितश्च क्षियो दीर्घाद श्यो स्पर्शे ऐञ्चो न पादाने दिवो विजिगीषायां निर्वाणो वाते शुषः कः पचोवः क्षायोमः प्रस्त्योऽन्यतरस्याम् अनुपसर्गात् फुल्लक्षीपकृशोल्लाघाः नुदविदोन्दत्राग्राह्रीभ्योऽन्यतरस्याम् नद्याख्याप्रमूर्च्छिमदां वित्तो भोगप्रत्यययोः भित्तं सकलं ऋणमाधवर्ण्ये न सत्तनिषत्तानुत्तप्रदूर्तसूर्तगूर्तानि छन्दसि क्विन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः मुवोश्च ससजुषोरुः अवयाश्वेदवाः पुरोडाश्च अहन् रोसुपि अम्नरूदरवरीत्युभयथा छन्दसि भुवश्च महाव्याहृतेः वसुस्रंसु ध्वंसन दुहान्तः तिप्यनस्तेः सिपि धातोरुर्वा दश्च र्वोरुपधाया दीर्घैकः हलि च उपाधायां च नभकुर्च्छुराम् अधसोऽसेर्दादुदोमः एत ईद्बहुवचने
वाक्यस्य टे पुलुद उदात्तः प्रत्यभिवादे शूद्रे दूराद्धूते च हैहे प्रयोगे हैहयोः गुरोरनुतोऽन्यन्त्यस्याप्येकैकस्य प्राजाम् ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौषड्वौषडावहानामादेः अग्निप्रेषणे परस्य च विभाषा पृष्ठप्रतिवचनेः निगृह्यानुयोगे च आम्रेडिदं वत्सने अङ्गयुक्तं तिङाकाङ्क्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नान्ताभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरि स्विदासीदिति च स्वरिरमाम्रेडिते सूयासम्मदिकोपकुत्सनेषु शियासि प्रैषेषु तिङाकाङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः पुरुधा वै च इदुतौ एचो प्रगृह्य दूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्वावचि संहितायाम् पूर्वत्राचि षडोर्न सत्तेत ईचिदित्यष्टौ इति अष्टमाध्याये द्वितीयः पादः। ओम श्री गुरुभ्यो नमः। अष्टाध्यायी सूत्रपाठे अष्टमाध्याये तृतीयः पादः। मधुवसोरु संबुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा आतोटि नित्यम् अनुनासिकात् परोनुस्वारः समस्सुटी पुमःखय्यं परे नश्चव्यप्रशान् उभयथर्क्षु दीर्घादटि समानपादे नृन्पे स्वदवान् पायौ कानाम्रेडिते डोढे लोपः रोरि खर्वसानयोर्विसर्जनीयः रोसुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरशाकटायनस्य लोपशाकल्यस्य ओतोगार्ग्यस्य उञिजपदे हलि सर्वेषां मोनुस्वारः नश्चापदान्तस्य झलि मोराजिसमह्क्वौ हेमपरे वा न परे नः णोः कुक्टुक्षरी डस्सिधुट नश्च शितुक नमो ह्रस्वादचिङमुन्नित्यं मय उञो वो वा विसर्जनीयस्य सः शर्परे विसर्जनीयः वाशरी कुप्वोः कहपौ च सोपदादौ इनशः नमस्पुरसोर्गत्योः इदुदुपधस्य च प्रत्ययस्य तिरसोऽन्यतरस्य द्विस्त्रिचतुरिति कृत्वोऽर्थे इसुसोत्सामर्थ्ये नित्यं समासेनुत्तरपदस्थस्य अधकृगमिगं सकुम्भपात्र कुशाकर्णीष्वनव्ययस्य अधशिरसि पदे कस्कादिषु च छन्दसि वा प्राम्रेडितयोः कः करत्करति कृति कृतेष्वनदितेः पञ्चम्या परावध्यर्थे
पादौ च बहुलं षष्ट्या पदिपुत्रपृष्ठपारपदपयस्पोषेषु इडाया वा अपदान्तस्य मूर्धन्यः सहे साडसः इन्कोः नुं विसर्जनीय शर्व्यवायेऽपि आदेशप्रत्यययोः शासिवसिघसीनाञ्च स्तौतिन्योरेव शन्यभ्यासाद सस्विधि स्वति सहीनाञ्च प्राक्सिदादड्व्यवायेऽपि स्तादिष्वभ्यासेन चाभ्यासस्य उपसर्गा सुनोति सुवदिष्यति स्तौति स्तोभति स्तासेनय सेदसि च संज्ञस्वैञ्जां सदिरप्रदेः स्तन्भेः अवाचालम्बनाविदूर्ययोः वेश्च स्वनो भोजने परिनिविभ्य सेवसित सयसि उसः सुस्तु स्वैञ्जां शिवादीनां वाड्व्यवायेऽपि अनुविपर्यभिनिभ्य स्यन्दतेरप्राणिषु वे स्कन्देरनिष्ठायां परेश्च परिस्कन्दः प्राच्यभरतेषु स्फुरति स्फुरत्योर्निर्निविभ्यः वे स्नभ्नादेर्नित्यम् इणशीद्वं लुङ् लिटां धोङ्गाद विभाषेटः समासेऽङ्गुले सङ्गः भीरोस्थानम् अग्नेस्तुत्स्तोमसोमाः ज्योतिरायुषस्तोमः मातृपितृभ्यां स्वसा मातुपितुर्भ्यामन्यतरस्याम् अभिनिसस्तनश्शब्दसंज्ञायाम् उपसर्गप्रादुर्भ्यामस्तिर्यच् परः सुविनिर्दुभ्य सुपि सूदि समाः निनदीभ्यां स्नादे कौशले सूत्रं प्रतिष्णादं कपिष्ठलो गोत्रे पृष्ठोऽग्रगामिनी वृक्षासनयोर्विष्टरः छन्दो नाम्नि च गव्युदिभ्यां स्थिरः विकुशमि परिभ्यस्थलम् अम्बाम्ब गोभूमि सव्यापद्वित्रिकुशे कुशं कङ्गुमञ्जि पुञ्जि परमेर्बर्हिर्दिव्यग्निभ्यस्तः सुषामादिषु च हेदि संज्ञायामगात नक्षत्राद्वा ह्रस्वात्तादौ तद्धिते निसत्तपदावनासेवने युष्मत्तत्तचक्षुष्वन्दः पादं यजुष्येकेषां स्तुतस्तोमयोश्छन्दसि पूर्वपदाद सुञः सनोतेरनः सहे पृतनर्ताभ्यां च नरपरसृजिस्पृशि स्पृहि सवनादीनां सात्पदाद्योः सिचोयङि सेधतेर्गतौ निस्तब्धौ च सोडः स्तम्भुसिवुसहां चङि सुनोदेस्य सनोः सदे परस्य लिटि निव्यबिभ्योऽड्यवायेवाश्छन्दसि मधुवसोरुञिचे दुदुपधस्य स्तौतिन्योर्भीरोर्हर्स्वात्तादेकोनविंशतिः इति अष्टमाध्याये तृतीयः पादः। अध चतुर्थपादः रसाभ्यां नोणः समानपदे
अट्कुप्वां नुं व्यवायेऽपि पूर्वपदात् संज्ञायामगः वनं पुरगामिश्रका सारिका कोटराग्रेभ्यः प्रनिरन्दशरे क्षुप्लक्षाम्रकार्च्यखदिरपीयूक्षाभ्यो संज्ञायामपि विभाषौषधि वनस्पतिभ्यः अह्नोदन्ताद् वाहनमाहिताद् पानन्देशे वाभावकर्णयोः प्रातिपदिकान्तनुं विभक्तिषुजा एकाजुत्तरपदेन कुमति च उपसर्गाद समासेऽपि पिणोपदेशस्य हिनुमीना आनिलोट नेर्गदनदपतपद घुमास्यति हन्ति याति वातिद्रातिप्साति वपति वहति शाम्यति चिनोति देग्धिषुजा शेषे विभाषाकखादावशान्त उपदेशे अनितेः अन्तः उभौ साभ्यासस्य हन्तेरत्पूर्वस्य वमोर्वा अन्तरदेशे अयनञ्च छन्दसृतवग्रहाद् नश्च धातुस्तोरुषुभ्यः उपसर्गाद् बहुलं कृत्यजः नेर्विभाषा हलश्चेजुपधाद् इजादे सनुमः वानिं सनिक्ष निन्दां न बाभूपूकमिगमिप्यायी वेपां षात्पदान्ताद् न शेषान्तस्य पदान्तस्य पदव्यवायेऽपि शुभ्नादिषु च स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरनां तोषि शात् यरोनुनासिके नुनासिको वा अचोरहाभ्यां द्वे अनजिजा नादिन्याक्रोशे पुत्रस्य शरोची त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां जलां जषि अभ्यासे चर्चा खरिजा वावसाने अणो प्रगृह्यस्यानुनासिकः अनुस्वारस्य यै परसवर्णः वापदान्तस्य तोर्लि उदस्तास्तम्भोः पूर्वस्य झयोः न्यतरस्य षष्ठोटि हलोयमां यमिलोपः झरोझरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्यकाश्यपकालवानाम् इति रसाभ्यामुभौष्टु नोदस्थाष्टौ इति अष्टमाध्याये चतुर्थपादः इति अष्टाध्यायी सूत्रपाठे अष्टमोऽध्यायः। ओम।